नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः सर्वसंपत्स्वरूपायै सर्वदात्र्यै नमो नमः पद्मासनयै पद्मिन्यै वैष्णव्यै च नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिं प्रदायिन्यै च हर्षदायै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै पद्मायै च नमो नमः संपत्यधिष्ठातृदेव्यै च महादेव्यै नमो नमः शस्याधिष्ठाद्रिदेव्यै च शस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मी लक्ष्मीशिरोदसागरे स्वर्गलक्ष्मीरिन्द्रगृहे राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभी सा गवां माता दक्षिणायज्ञकामिनी अदितिर्दैव माता त्वं कमला कमलालय स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णु स्वरूपा च सर्वाधारा वसुंधरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा त्वया विना जगत् सर्वे भस्मीभूतम् असारकम् जीवन्मृतं च विश्वं च शवतुल्यं त्वया विना सर्वेषां च परामाता सर्वबान्धवरूपिणी त्वया विना न संभाप्यो बाध्ववैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्वत्वया युक्तः सः सबन्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा त्वं सर्वदा माता सर्वेषां सर्विवश्वतः मातृहीनस्नत्यत्वा वा सचेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितं सुप्रसन्नस्वरूपा त्वं प्रसन्ना भवाम्बिके वैरग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुकः सर्वसंपद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितं प्रभावां च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परं ऐश्वर्यमेव च इत्युक्तं वाञ्च महेन्द्रश्च सर्वैः सुरगणैः सह प्राणामांसाश्रुनेत्रो मूर्धना चौव पुनः पुनः ब्रह्मा च षड्करश्चौव शेषो धर्मश्च केशवः ययुदैवाश्च सन्तुष्टः स्वं स्वं स्थानश्च नारद देवी ययो ये हरे क्रोडं दृष्टाक्षिरोदशायिनः ययतुश्चौ यस्वगृहं ब्रह्मेशानी च नारद
दत्त्वा शुभाशिषं तौ च देव्यभ्यः प्रीतिपूर्वकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठे नः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुन्नरः पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्द्रुणां। सिद्धस्तोत्रं यदि पठेन्मास्मेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः। पद्मासनयै पद्मिन्यै वैष्णव्यै च नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिं प्रदायिन्यै च हर्षदायै नमो नमः। कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै पद्मायै च नमो नमः। सम्पत्यधिष्ठातृदेव्यै च महादेव्यै नमो नमः। शस्यादिष्ठाद्रिदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठे या महालक्ष्मी लक्ष्मीर्शिरोदसागरे स्वर्गलक्ष्मीरिन्द्रगृहे राजलक्ष्मीर्नपालये। गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिः सा गवां माता दक्षिणायज्ञकामिनी। अदितिर्दैवमाता त्वं कमला कमलालय स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। त्वया विना जगत्सर्वे भस्मीभूतम् असारकम् जीवन्मृतं च विश्वं च शवतुल्यं त्वया विना। सर्वेषां च परामाता सर्वबान्धवरूपिणी त्वया विना न सम्भाप्यो बाध्ववैर्बान्धवः सदा। त्वया हीनो बन्धुहीनस्वत्वया युक्तः सः सबन्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। तथा त्वं सर्वदा माता सर्वेषां सर्विवश्वतः मातृहीनस्नत्यत्वा वा सचेज्जीवति दैवतः। त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितं सुप्रसन्नस्वरूपा त्वं प्रसन्ना भवाम्बिके। वैरग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुकः। सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये। ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितं प्रभावां च प्रतापं च सर्वाधिकारमेव च।
जयं पराक्रमं युद्धे परं ऐश्वर्यमेव च इत्युक्तं वाच महेन्द्रश्च सर्वै सुरगणै सह प्राणामांसाश्रुनेत्रो मूर्धना चौव पुनः पुनः ब्रह्मा च षड्करश्चौव शेषो धर्मश्च केशवः ययुदैवाश्च सन्तुष्ट स्वं स्वं स्थानश्च नारद देवी ययो ये हरे क्रोडं दृष्टाक्षिरोदशायिनः ययतुश्चौ यस्वगृहं ब्रह्मेशानी च नारद दत्त्वा शुभाशिषं तौ च देव्यभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठे नः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुन्नरः पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणां सिद्धस्तोत्रं यदि पठेन्मास्मेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः।